अस्तु। पूर्ववर्गे अस्त्य प्रयुक्तः इति एकं वार्तिकमादाय चर्चा प्रचलति। तत्र त्रीणि कारणानि भाष्यकारः वदति। तत्र चतुर्थं कारणमस्ति सर्वे देशान्तरे इति चतुर्थं कारणम्। पूर्वं दीर्घसत्रवत् इति उदाहरणं दर्शितवान् आसीत्। यद्यपि प्रयोगे नास्ति तथापि यथा ऋषि संप्रदायः अस्ति तथा एषः अपि तथैव द्रष्टव्यः इति सः वदति। यद्यपि एते शब्दाः चतुर्थं कारणं सः वदति, यद्यपि एते शब्दाः अस्मिन् देशे न प्रयुज्यन्ते तथापि अन्यस्मिन् देशे अवश्यं प्रयुज्यन्ते एव। के शब्दाः, केषां शब्दानां विषये चर्चा प्रचलति इत्युक्ते ऊष, तेर, चक्र, पेच इत्यादीनां शब्दानाम् अन्यत्र देशे अवश्यं प्रयोगः स्यात् इति। सर्वे देशान्तरे, सर्वे खलु अपि एते शब्दाः देशान्तरेषु प्रयुज्यन्ते इति भाष्यकाराः वदन्ति। तर्हि सः आक्षेपकर्ता वदति न यदि देशान्तरे प्रयुज्यन्ते तर्हि ते शब्दाः अवश्यम् उपलब्धाः स्युः, किन्तु कुत्रापि अहं तान् शब्दान् न पश्यामि, न चैव उपलभ्यन्ते इति सः आक्षिपत्। तदानीं भाष्यकाराः वदन्ति न उपलभ्यते वा, उपलब्धये यत्नः क्रियताम्, यत्नं करोतु। यावत् पर्यन्तं तेषां शब्दानाम् उपलब्धिं भवान् करोति तावत् पर्यन्तं यत्नं करोतु। उपलब्धौ यत्नः क्रियताम्। अहं किम् उक्तवान्? सर्वे देशान्तरे इति। इत्युक्ते देशान्तरं नाम अन्यः देशः, देशान्तरम् अन्यः देशः इति समीपे विद्यमानं देशं भवान् स्वीकृतवान् वा? तथा मास्तु। महान् शब्दस्य प्रयोगविषयः, शब्दस्य प्रयोगविषयः इत्युक्ते शब्दः कुत्र कुत्र प्रयोगे अस्ति इति भवान् जानाति वा? शब्दप्रयोगं कुत्र कुत्र कुर्वन्ति इत्युक्ते वसुमती, सप्तद्वीपा वसुमती। भूमौ सप्तद्वीपाः सन्ति। तत्र सर्वत्र भवान् गत्वा दृष्टवान् वा? त्रयः लोकाः, सप्तद्वीपाः के के? जम्बूद्वीपः, प्लक्षद्वीपः, शाल्मलीद्वीपः, कुशद्वीपः, क्रौञ्चद्वीपः, शाकद्वीपः, पुष्करद्वीपः इति सप्तद्वीपाः सन्ति। तत्र वयम् अस्माकं प्रातःकालेषु सङ्कल्पे वदामः जम्बूद्वीपे, भारतवर्षे, भरतखण्डे। वस्तुतः भारतदेशः इत्युक्ते इदानीं यः अस्माभिः दृश्यमानः सः न, तत्र कश्चन अखण्डः देशः एव भारतदेशः अस्ति। तत्र सप्तसु द्वीपेषु जम्बूद्वीपे मात्रं भवान् वदति, सप्तसु द्वीपेषु अपि भवान् गत्वा पश्यतु, तत्र सर्वत्र एतादृश शब्दानां प्रयोगः अस्ति। एवं त्रयः लोकाः, के लोकाः? भूर्भुवस्सुवः इति त्रिष्वपि लोकेषु भवान् अन्वेषणं कृतवान् वा? चत्वारः वेदाः। इदानीं देशविषये सप्तद्वीपा वसुमती, त्रयः लोकाः इति उक्तं। साहित्यविषये, वाङ्मयविषये चत्वारः वेदाः इत्युक्तं। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्वणवेदः इति चतुर्षु अपि वेदेषु भवान् परिशीलितवान् वा? भवान् समग्रतया चतुरः अपि वेदान् दृष्टवान् अस्ति वा? सरहस्याः, सर्वेषां वेदानां रहस्यग्रन्थाः सन्ति। रहस्यग्रन्थाः नाम
उपनिषद ग्रंथः अथवा स्मृति ग्रंथः एवं सर्वान् रहस्य ग्रंथान् भवान् पठितवान् वा? बहुधा भिन्नाः। कथम्? 100 अध्वर्युशाखाः। यजुर्वेदस्य 100 प्रभेदाः आसन्। इदानीम् अतीव अल्पाः प्रभेदाः एव सन्ति। 100 अध्वर्युशाखाः। सहस्रवर्त्मा सामवेदः। सामवेदस्य 1,000 शाखाः आसन्। 21 बाहुवृच्यं। ऋग्वेदस्य 21 शाखाः सन्ति। 9 अथर्वणः वेदः। 9 शाखाः सन्ति अथर्वणवेदस्य। वाको वाक्यम् एतद् मात्रं न, वेद चतुष्टयं मात्रं न, वाको वाक्यं। वाको वाक्यं नाम उक्ति प्रत्युक्ति ग्रन्थः। इत्युक्ते किं स्विद् आवपनं महत्, लोके किं महत् इत्युक्ते भूमिरायतनम् महत् इति वदन्ति। एवम् उक्त्वा प्रत्युक्तिं करोति इति वाको वाक्य ग्रन्थः इति वदन्ति। इतिहासाः सन्ति। इतिहासद्वयमस्ति। पुराणानि सन्ति। वैद्यकं चरकादीनां वैद्यकशब्देन ग्रहणम्। एतावान् शब्दस्य प्रयोगविषयः इति भाष्यकारः वदति। संस्कृतं कुत्र कुत्र प्रयोगे आसीत् इति भाष्यकारः बहु सुन्दरतया प्रतिपादयति। संस्कृतं केवलं यत्र कुत्रचित् एकत्र इति न, एतावान् तस्य प्रयोगविषयः। एवं भवान् सर्वेषु स्थानेषु 7 द्वीपेषु अपि शब्दाः प्रयुज्यन्ते। सर्वान् प्रयोगान् दृष्ट्वा परिशील्य अस्ति अप्रयुक्तः इति भवान् वदति वा? 3 लोकेषु अन्विष्य एते शब्दाः अप्रयुक्ताः इति वदसि किम्? चतुरः अपि वेदान् परिशील्य भवान् प्रयोगे नास्ति इति वदति वा? रहस्य ग्रन्थान् परिशील्य प्रयोगे नास्ति इति वदति वा? वेदानाम् एतावत्यः शाखाः सन्ति, ताः सर्वाः अधीत्य प्रयोगे न सन्ति इति वदति वा? वाको वाक्यम्। इतिहासः पुराणं। वस्तुतः भाष्यकारः वदति भवान् एतत् सर्वं श्रुतवान् अपि स्यात् इति मम विश्वासः नास्ति इति वदति। शब्दप्रयोगस्य विषयाः सन्ति एते सर्वे। एतत् सर्वम् अश्रुत्वा सन्ति अप्रयुक्ताः इति कथनं तावत् साहसमात्रम्। सहसा त्वया उच्यमानम्। वस्तुतः तद् सत्यं नास्ति। एतस्मिंश्च अतिमहति शब्दस्य प्रयोगविषये किञ्चन शब्दस्य प्रयोगविषयः महान् अस्ति। तत्र तत्र ते शब्दाः नियतविषयाः दृश्यन्ते। केचन शब्दाः तस्मिन् तस्मिन् अर्थे नियताः सन्ति। देशेषु अपि नियताः सन्ति। तद्यथा अग्रिमं दर्शयति। प्रयोगवैविध्यं भाष्यकारः आभिः पंक्तिभिः दर्शयति। शवतिर्गतिकर्म काम्बोजेष्वेव भाषितो भवति। शवति इति क्रियापदमस्ति। शवति इत्युक्ते कम्बोज देशे गच्छति इति अर्थः। शवति शवतः शवन्ति इत्युक्ते गच्छति गच्छतः गच्छन्ति इति अर्थः। स एव धातुः विकारे आर्यदेशे भारतदेशे प्रयुज्यते। विकारे येन आर्याः भाषन्ते शवः इति। भारतदेशे शवः इत्युक्ते मृतशरीरम् इति वयं वदामः। हम्मतिः सुराष्ट्रेषु हम्मति इति शब्दप्रयोगं कुर्वन्ति गत्यर्थे सुराष्ट्रदेशे। रंहतिः प्राच्यमध्येषु। प्राच्यमध्यम् इत्युक्ते इदानीन्तन मिडिल ईस्ट इति स्वीकर्तुं शक्नुमः। प्राच्यमध्येषु गच्छति इत्यर्थे रंहति इति वदन्ति। गमिमेव तु आर्याः प्रयुञ्जते। आर्याः गमिमेव प्रयुञ्जते। दातिर्लवनार्थेषु प्राच्येषु। दा धातुः लवनं कर्तनम् इति अर्थे। दात्रम् उदीच्येषु अन्येषु देशेषु दात्रम् इति प्रयोगः। एवं भाष्यकारः तत्र तत्र विद्यमानानां शब्दानां प्रयोगं दर्शयन्नस्ति। प्रयोगं दर्शयन्नेव सः वदति। एवं एकैकः शब्दः तस्मिन् तस्मिन् अर्थे भिन्न भिन्न देशे प्रयुज्यमानः अस्माभिः दृश्यते।
अन्यस्मिन् देशे एवम् अर्थेन प्रयुज्यते एवम् उक्त्वा तस्य निराकरणं कृत्वा अन्ते अप्रयुक्तः इति भवान् वदति किल एतेऽपि शब्दाः प्रयुक्ताः एव सन्ति ये चाप्येते भवतः अप्रयुक्ताः अभिमताः शब्दाः एतेषामपि प्रयोगः दृश्यते कुत्र इत्युक्ते वेदे इति प्रदर्शयति वेदस्य पंक्तिः दर्शयति यद्वो रेवती रेवत्यन्तमूष यन्मे नरश्रुत्यं ब्रह्मचक्र ऊष तेर ब्रह्मचक्र इति शब्दाः न सन्ति इति किल भवान् उक्तवान् अहं दर्शयामि वेदे तस्य प्रयोगं दर्शयामि इति भाष्यकाराः वदन्ति इदानीम् एतत् सर्वं कथं साध्यं स्यात् सर्वेषु देशेषु ते गत्वा दृष्टवन्तः इति वा अथवा सर्वाणि काव्यानि परिशील्य दृष्टवन्तः इति वा एतेषां यौगिकशक्तिकारणेन एतत् सर्वमपि जातमस्ति इति वयं चिन्तयामः सामान्यविषयः नास्ति केवलम् एकस्य शास्त्रस्य प्रणयनं नाम बालानां क्रीडाविषयः न कथं परिशीलनं करणीयम् इत्यस्य एकं केवलम् उदाहरणं दर्शयति भाष्यकारः भवता एतावत् अन्वेषणं कृतं चेदपि भवान् एतत् प्राप्तुं न शक्नोति इत्येव सः यत्राणश्चक्रं जरसा तनूनाम् इति एते शब्दाः प्रयोगे सन्ति इति भाष्यकारः प्रदर्शितवान् अतः अस्य वादस्य निराकरणं कृतम् एतावता शब्द विषय प्रदर्शन अधिकरणम् इत्युक्ते शब्दस्य एतावन्तः प्रयोग विषयाः सन्ति इति एतद् अधिकरणम् अत्र समाप्तिम् एति अत्र विषयः कः इत्युक्ते अस्त्य प्रयुक्तः इति वार्तिकम् आरब्धम् अस्ति सिद्धे शब्दार्थ संबंधे इत्येव प्रथमम् उक्तम् शब्दानुशासनं कस्मिन् सन्दर्भे कथम् आरब्धम् इति प्रश्नस्य उत्तरत्वेन सिद्धे शब्दार्थ संबंधे इत्युक्ते तत्र इयं प्रतिज्ञा फलति शब्दः पूर्वमेव विद्यमानः अस्ति प्रयुक्ताः शब्दाः तत्रापि शिष्टैः प्रयुक्ताः शब्दाः शिष्टैः प्रयुक्तान् शब्दान् उपादाय तेषामेव अनुशासनम् अत्र शास्त्रे क्रियते इति अस्य उत्तरस्य इदं तात्पर्यं व्याकरणशास्त्रेण नूतन शब्दानाम् उत्पत्तिः न क्रियते लोके प्रयोगे विद्यमानानां शब्दानां लक्षणमेव अनेन शास्त्रेण प्रतिपाद्यमानमस्ति तत्र तेषु शब्देषु प्रकृतिप्रत्यय विवेचनं प्रदर्श्य समानजातीयकेषु शब्देषु यदा एकस्मिन् शब्दे प्रकृतिप्रत्यय विभाग ज्ञानम् एवमेव भवति विभागः एवमेव भवति इति प्रदर्श्यते तेन किं भवति इति पृष्टे यस्य शब्दस्य विषये अस्माभिः लक्षणसमन्वयः क्रियते तत्सदृशाः यदि अन्ये शब्दाः भवेयुः तर्हि ते सर्वेपि शब्दाः साधवः शब्दाः इति तत्सदृशाः एव साधवः तद् विसदृशाः असाधवः इत्येतादृशं ज्ञानं वयं शब्दप्रयोगविषये प्राप्नुमः तदेव फलम् तदानीं पृष्टं ननु प्रयुक्तानाम् इदमन्वाख्यानम् इति उक्तं किल अप्रयुक्ताः अपि शब्दाः सन्ति इति सः पृच्छति सः किं पृच्छति अप्रयुक्ताः शब्दाः अपि अनेन शास्त्रेण अन्वाख्यायन्ते तद् कथं भवतः प्रतिज्ञा विरोधः खलु इति सः पृच्छति तदानीं किं भवति अप्रयुक्तानां शब्दानाम् अनुशासनं यदि व्याकरणशास्त्रेण क्रियते तर्हि अप्रयुक्ताः ते शब्दाः असाधवः इति सिद्ध्येत यतः
शिष्टैः अपरिगृहीताः शब्दाः असाधवः इति भवति। एवञ्च शिष्टप्रयोगे न सन्ति एते शब्दाः तर्हि ते शब्दाः असाधवः इत्यपि सिद्ध्यति। असाधुशब्दानाम् अनुशासनम् अत्र क्रियते इत्यपि सिद्ध्यति इत्येतादृशाः अनेके दोषाः आपतिताः। अतएव अप्रयुक्तः इत्यस्य निराकरणं कर्तुम् अप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगः, अप्रयोगः प्रयोगन्यत्वात् इति द्वितीयं वार्तिकम्, अप्रयुक्ते दीर्घसत्रवत् इति तृतीयं वार्तिकम्, सर्वे देशान्तरे इति चतुर्थं वार्तिकम्। इति वार्तिकचतुष्टयेन अस्य प्रयुक्तः इति वादस्य निराकरणं कुर्वन्ति भाष्यकाराः। वस्तुतया पक्षान्तरैः अपि परिहाराः भवन्ति इति व्याकरणशास्त्रे बहुत्र अयं न्यायः स्वीक्रियते। इतरशास्त्रेषु एकस्य आक्षेपस्य निराकरणं यदि प्रथमम् एकया युक्त्या क्रियते तर्हि द्वितीया युक्तिः यदि आरभ्यते इतरशास्त्रेषु तस्य अर्थः कः इत्युक्ते प्रथमयुक्तौ केचन दोषाः सन्ति, द्वितीययुक्तौ केचन दोषाः सन्ति, तृतीययुक्तौ केचन दोषाः सन्ति, अतः अग्रिमा युक्तिः आरभ्यते इति अन्येषु शास्त्रेषु वदन्ति। परन्तु व्याकरणशास्त्रे कथमस्ति, पक्षान्तरैः अपि परिहाराः भवन्ति इति उच्यते। प्रथमपक्षेण यदि आक्षेपः खण्ड्यते तदनन्तरमपि यदि द्वितीयपक्षः आरभ्यते तर्हि प्रथमपक्षे दोषः अस्ति इति अर्थः न, अन्यः अपि तत्र कश्चन पक्षः अस्ति, तस्य आक्षेपस्य खण्डनाय अन्योपि पक्षः अस्ति इति पक्षस्य पक्षान्तर अदूषकत्वं, पक्षान्तरैः अपि परिहारः भवितुमर्हति इति सः अन्य एकं कारणं प्रदर्शयति। पक्षान्तरैः अपि परिहाराः भवन्ति इत्येवं वदति। तद्वत् अत्रापि अस्माभिः ज्ञातव्यम्। इतः परं भाष्ये प्रवृत्तिनिमित्तानि चत्वारि इति स्वीकृत्य कश्चन पक्षः उपस्थाप्यते, तदनन्तरं तावत् प्रवृत्तिनिमित्तानि त्रीण्येव इत्यादृत्य आक्षेपस्य खण्डनं क्रियते। इतः परम् एतादृशस्थलेषु प्रथमं तावत् दोषः अन्यस्मिन् पक्षे, परन्तु परिहारः अन्यस्मिन् पक्षे इत्येतत् कथं घटते इति पृष्टे ननु परिहारार्थम् अन्यं पक्षं वयम् आश्रयामः इति तथापि व्यवहारः दृश्यते व्याकरणशास्त्रे। एवञ्च एवं व्याकरणशास्त्रस्य एषा शैली, बहवः पक्षाः भवन्ति चेदपि बहून् वादान् प्रदर्शयति। वयं पूर्वमपि दृष्टवन्तः, एकवारम् इति न, एकस्यैव वादस्य निमित्तं बहून् वादान् भाष्यकाराः प्रदर्शयन्तः भवन्ति। एवञ्च अप्रयुक्तः शब्दः अस्ति इत्युक्ते अप्रयुक्तः शब्दः कदापि भवितुं नार्हति इति विश्वासपूर्वकं प्रथमं वार्तिकम्। अर्थे शब्दप्रयोगात् सर्वस्य इत्युक्ते ऊष तेर चक्र पेच इति एतेषां शब्दानां केचन अर्थाः सन्ति वा? आम्, सन्ति। सन्ति इत्युक्ते तदेव पर्याप्तम्। अप्रयुक्तः इति किमर्थम्? अप्रयुक्तः इति चेत् न अर्थे शब्दप्रयोगात्। यदि अर्थः स्यात् तर्हि तेषां प्रयोगः भवत्येव। प्रथमम् एतत्। एकनिमिषम्।
दृश्यते वा? आं महोदय। अस्तु। अस्तु, यद्यपि अर्थे शब्दाः प्रयुज्यन्ते तेषां प्रयोगः भवत्येव, प्रयोग अर्हता तेषां शब्दानां भवत्येव, प्रथमम् एतत्। तदनन्तरं ननु यद्यपि अर्थे शब्दप्रयोगः तथापि लोके केनापि न प्रयुज्यते इति पृष्टे यदि बहुलम् एते शब्दाः न प्रयुज्यन्ते तर्हि तत्र किं कारणम् इति पृष्टे प्रयोग अन्यत्वात् इति द्वितीयं कारणम् उक्तम्। एतेषां तिङन्तानां ऊष तेर पेच चक्र इत्येतेषां तिङन्तानां शब्दानां स्थाने कृदन्ताः शब्दाः ये प्रयुक्ताः तेऽपि साधवः एव इति। तर्हि एते ऊष तेर चक्र इत्येते तिङन्ताः न प्रयुज्यन्ते इति मदुक्तिः साधुरेव इति सः वदेत् तर्हि यद्यपि एतेषां शब्दानां प्रयोगं भवान् न पश्यति तथापि दीर्घसत्रवत् तेषां विषये व्याकरणशास्त्रेण लक्षणं कर्तव्यमेव अस्ति इति तत् तृतीयकारणरूपेण एवम् उक्तं। दीर्घसत्राणि वार्षशतिकानि दीर्घसत्राणि इति तृतीयं कारणम् उक्तं। चतुर्थं कारणमस्ति अप्रयोगः इति त्वया उक्तं किल। कस्मिंश्चित् प्रदेशे विद्यमानान् प्रयोगान् कस्मिंश्चित् साहित्ये विद्यमानान् प्रयोगान् दृष्ट्वा भवान् एवं वदन् अस्ति अप्रयुक्ताः शब्दाः इति। शब्दस्य प्रयोगविषयः अस्माकं कल्पनातीतः। बहवः लोकाः बहवः देशाः सन्ति। भवता एकस्मिन् देशे कुत्रचित् द्वित्रेषु देशेषु अन्विष्य एवम् उक्तं स्यात्, किन्तु बहवो देशाः त्रयः लोकाः सप्तद्वीपा वसुमती सप्तद्वीपाः सन्ति, बहुविधाः शब्दविषयाः सन्ति इति तत्सर्वं प्रदर्शितं। तत्सर्वं त्वया अन्विष्टं वा? नैव अन्विष्टं स्यात्, यतः एकेन मनुष्येण सर्वेषाम् अन्वेषणं कर्तुं न शक्यते इति। तत्सर्वम् अननुनिशम्य तत्सर्वम् अश्रुत्वा अत्र प्रयोगं करोति। एतावन्तं शब्दस्य प्रयोगविषयम् अननुनिशम्य अश्रुत्वा सन्ति अप्रयुक्ताः इति वचनं केवलं साहसमात्रमेव इति। एतदेव भाष्यकाराणां प्रतिपादन स्वारस्यं भवति। ये चाप्येते भवता अप्रयुक्ताः अभिमताः शब्दाः तेषामपि प्रयोगः दृश्यते एव। अस्ति प्रयुक्तः इति वदन्नेव सः न प्रयोगं प्रदर्शयामि इत्यादौ एव वक्तुं शक्नोमि। इदानीं भाष्यकारः आदौ एव एतत् सर्वं वक्तुं शक्नोति स्म, आरम्भे एव एवं सर्वं वक्तुं शक्नोति। तथापि अस्माकं बुद्धिवैशद्य प्राप्त्यर्थम् इत्थं वादाः प्रदर्शिताः। अस्तु भवान् कुत्र इति वदतु इति यदा प्रदर्शयति वेदे तद्यथा यद्वो रेवती रेवत्यन्तमूष यन्मे नरश्रुत्यं ब्रह्मचक्र यत्रा नश्चक्रा जरसं तनूनाम् इति। एवं ऊष शब्दः चक्र शब्द चक्र इत्युक्ते कृतवन्तः, ऊष इत्युक्ते उषितवन्तः इति। एवं बहून् शब्दान् वेदतः अपि भाष्यकाराः प्रदर्शयन्ति इति। एतेषामपि प्रयोगाः सन्ति इत्येव ज्ञायते। एतेन अधिकरणेन शब्दविषयप्रदर्शनम् शब्दविषयप्रदर्शनाधिकरणम् इत्युक्ते व्याकरणशास्त्रेण येषां येषां शब्दानां निष्पत्तिः साध्यते
येषां येषां शब्दानां निष्पत्तिं वयं जानीमः ते सर्वेपि शब्दाः अस्माकं प्रदेशे अस्माकं साहित्येषु अस्माकं कृतिषु अस्माकं प्राचीन ग्रन्थेषु न ते उपलभ्यन्ते शब्दाः इति कृत्वा ते शब्दाः असाधवः इति प्रतिज्ञा नैव कर्तव्या, परन्तु शब्दस्य व्याकरणशास्त्र प्रतिपाद्यस्य शब्दस्य व्याकरण रूप लक्षण लक्षितस्य शब्दस्य प्रयोगः अन्यत्र कुत्रचित् भवितुमर्हति इति तथा अस्य अधिकरणस्य सारः प्रदर्शितः। इतः परं शब्दज्ञानस्य धर्मजनकताधिकरणम् इति अग्रिमः विषयः। इदानीं साधुः शब्दः अस्ति। अयं साधुशब्दः इति कश्चन जानाति, तर्हि तस्य साधुशब्दज्ञानम् अस्ति इति वयं जानीमः। अन्यः कश्चन किं करोति, अयं साधुशब्दः इति न जानाति, अपि तु साधुशब्दस्य प्रयोगं करोति। तस्य सम्बन्धे प्रयोगे साधुत्वम् अस्ति। कश्चन कथमस्ति, अयं साधुशब्दः इति जानाति, ज्ञात्वा एव सः साधुशब्दस्य प्रयोगं करोति। एवमस्ति। तत्र इतः पूर्वं किमुक्तं, तत्र नियमः क्रियते, शास्त्रेण धर्मनियमः क्रियते इति उक्तं। तर्हि नियमस्य फलं किम् इति पृष्टे धर्मः इति उक्तवन्तः। कः नियमः? साधुशब्दानां विषये अन्वाख्यानं कृतं, साधुशब्दाः एव प्रयोक्तव्याः इति ज्ञायते। साधुशब्दानां प्रयोगेण किं भवति इति पृष्टे धर्मः भवति। धर्मः नाम पुण्यं। तर्हि व्याकरणशास्त्रेण नियमः क्रियते किल, नियमेन साधुशब्दज्ञानेन पुण्यं भवति इति व्याकरणशास्त्र सिद्ध नियमफलं वा अथवा साधुशब्दानां प्रयोगेणैव धर्मः इति नियमस्य फलम् इति स्वीकर्तव्यं वा इति प्रश्नः। किं पुनः शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे? अस्माकं संस्कृतभारते एकं पुस्तकमस्ति, ज्ञाने धर्मः उत प्रयोगे इति। एतस्मात् वाक्यखण्डात् तस्य पुस्तकं रचितवन्तः। केवलम् एकस्मात् वाक्यखण्डात् रचितः सः ग्रन्थः। किं वदति? व्याकरणशास्त्रेण साधुशब्दाः अन्वाख्याताः। किमर्थं साधुशब्दाः एव अन्वाख्याताः, असाधुशब्दाः किमर्थं न अन्वाख्याताः इति प्रश्नः। तेन किं ज्ञायते? साधुशब्देभ्यः असाधुशब्दाः व्यावर्त्यन्ते इति ज्ञायते। किमर्थं साधुशब्दाः एव गृहीताः इति प्रश्ने उत्तरं किं? साधुशब्दैरेव धर्मः भवति। साधुशब्दैः धर्मः भवति इत्युक्ते साधुशब्दानां ज्ञाने धर्मः भवति वा अथवा साधुशब्दानां प्रयोगे धर्मः भवति वा इति तस्मिन् सन्दर्भे एषः प्रश्नः क्रियमाणः अस्ति। अत्र पृच्छति, प्रश्नः ज्ञातः किल, शब्दानां ज्ञाने धर्मः वा शब्दानां प्रयोगेण एव पुण्यफलं वा इति पृच्छति। किं पुनः? शब्दस्य ज्ञाने धर्मः आहोस्वित् प्रयोगे। आहोस्वित् इत्युक्ते अथवा इति अर्थः। कश्चात्र विशेषः? ज्ञाने धर्मः इति चेत् तथा अधर्मः, ज्ञाने धर्मः इति चेत् तथा अधर्मः प्राप्नोति। यो हि शब्दान् जानाति अपशब्दानप्यसौ जानाति, यथैव हि शब्दज्ञाने धर्मः एवं अपशब्दज्ञानेपि अधर्मः। भवान् किमर्थम् एवं पृच्छति? ज्ञानेपि धर्मः भवतु, प्रयोगेपि धर्मः भवतु। धर्मः इत्युक्ते किं? पुण्यं।
अवश्यं धर्मः भवेत् इति निश्चितम्। नियमेन किं सिद्ध्यति? नियमस्वीकरणात् किं फलति इति पृष्टे धर्मः अवश्यं भवति इति। परन्तु धर्मः ज्ञानेन भवति वा धर्मः प्रयोगेण भवति वा इति चेत् कश्चात्र विशेषः? भवतः प्रश्नस्य कः भेदः, अनयोः मध्ये कः भेदः अस्ति? ज्ञाने धर्मः इति स्वीकारे किं किं फलं, किं किम् अनिष्टं? प्रयोगे धर्मः इति स्वीकारे किं किं फलं, किं किम् अनिष्टम् इति पृच्छति। ज्ञाने धर्मः इति चेत् तथा अधर्मः, ज्ञाने धर्मः इति चेत् तथा अधर्मः प्राप्नोति। भवान् किं वदति? ज्ञानेन धर्मः भवति इत्युक्ते ज्ञानेन अधर्मः अपि भवति। कथम् एतत्? ज्ञानेन धर्मः भवति इत्युक्ते भवान् कथं ज्ञानेन अधर्मः भवति इति वदति? किं कारणम् इत्युक्ते यदा कश्चन जनः अयं साधुशब्दः इति जानाति तदानीमेव सः एतद् भिन्नाः शब्दाः असाधवः इत्यपि जानाति। इदानीम् उदाहरणं गोतो नित् इति एकं सूत्रं स्वीक्रियताम्। तेन सूत्रेण गौः इति शब्दस्य प्रक्रिया व्याकरणशास्त्रे प्रदर्श्यते। तत्र व्याकरणशास्त्रेण गावी गोणी गोता गोपोतलिका इत्येवमादीनां शब्दानां प्रक्रिया नैव प्रदर्श्यते। परन्तु शिष्यस्य उभयविधं ज्ञानमपि अस्ति। कथं? सः लोकप्रयोगं पश्यति, लोकव्यवहारं पश्यति। लोके गौः इत्यपि प्रयुज्यते, गावी इत्यपि प्रयुज्यते, उभयविधमपि ज्ञानमस्ति। परन्तु शास्त्रेण गौः इति शब्दविषये एव अन्वाख्यानं कृतम् इति कृत्वा अयं गौः इति शब्दः साधुः इत्यपि जानाति। परन्तु साधुत्व असाधुत्व भेदं विना सः सर्वमपि जानाति। शास्त्रेण अन्वाख्यानं क्रियते इति कृत्वा गौः इत्येतस्मिन् शब्दे साधुत्वम् अस्ति इति सः जानाति। तर्हि तद्भिन्न शब्देषु असाधुत्वम् अस्ति इत्यपि सः जानाति। तर्हि ज्ञानेन धर्मः इत्युक्ते साधुत्वज्ञानेन धर्मः, साधुत्वविषयकज्ञानेन धर्मः इति यदि वयं स्वीकुर्मः तर्हि तस्मिन्नेव पुरुषे असाधुशब्दविषयकज्ञानमपि अस्ति। तर्हि असाधुशब्दविषयज्ञानात् तस्य अधर्मः अपि भवति इति प्रथमः क्लेशः। यदि ज्ञाने धर्मः इति चेत् तथा अधर्मः प्राप्नोति। यो हि शब्दान् जानाति अपशब्दानपि असौ जानाति। यदि ज्ञाने धर्मः इति स्वीकुर्मः तर्हि ज्ञानेन अधर्मः इत्यपि एकः पक्षः। किञ्च अन्यपि एकः क्लेशः, धर्मापेक्षया बहवः अधर्माः, बहूनि पापानि भवितुमर्हन्ति इति महत् कष्टकरमस्ति। किं कारणम् इत्युक्ते शब्दापेक्षया, साधुशब्दापेक्षया असाधवः शब्दाः बहवः सन्ति। गौः इति एकः साधुशब्दः, अस्यैव अपभ्रंशाः गावी गोणी गोता गोपोतलिका, केवलं चत्वारः शब्दाः। एवम् अनेके शब्दाः, अनेकेषां साधुशब्दानाम् अनेके अपभ्रंशाः। एकस्यैव साधुशब्दस्य चत्वारः अपभ्रंशाः सन्ति। तर्हि चतुरपशब्दविषयकज्ञानं यदि तस्य भवति तर्हि पापं चत्वारि प्लस् करणीयं भवति, पापानि चत्वारि अधिकानि भवन्ति। यदि ज्ञाने धर्मः इति अङ्गीकुर्मः तर्हि महत् कष्टं भवति। ज्ञाने धर्मः इति चेत् तथा अधर्मः इति वार्तिकम्। इदानीं भाष्यम्, अत्र स्टार् इति यद् कृतमस्ति, ज्ञाने धर्मः इति चेत् तथा अधर्मः इति तद् वार्तिकम्। तस्य अधः विद्यमानं तु भाष्यकाराणां वचनानि। यो हि शब्दान् जानाति अपशब्दान् अपि असौ जानाति
यथैव हि शब्दज्ञाने धर्मः एवम् अपशब्दज्ञानेऽपि अधर्मः अथवा भूयान् अधर्मः प्राप्नोति भूयांसः शब्दाः भूयांसः हि अपशब्दाः अल्पीयांसः शब्दाः अथवा इत्युक्ते कः अर्थः अधिकं पापं भवति किमर्थम् एवं वदति भूयांसः हि अपशब्दाः अल्पीयांसः शब्दाः एकैकस्य शब्दस्य साधु शब्दस्य बहवः अपभ्रंशाः तद्यथा गौः इत्यस्य गावी गोणी गोता गोपो तलिका इत्येवमादयः अपभ्रंशाः ओ एवमस्ति वा तर्हि आचारे नियमः आचारे पुनः ऋषिः नियमं वेदयते ते सुराः हेलयो हेलयेति कुर्वन्तः परा बभूवुः तर्हि एवं कुर्मः आचारः नाम शब्द प्रयोगः तर्हि ज्ञानं त्यजामः ज्ञाने धर्मः इति मास्तु प्रयोगे धर्मः इति पक्षं स्वीकुर्मः तर्हि ज्ञानेन धर्मः भवति इति कथने का समस्या इत्युक्ते असाधु शब्दानां ज्ञानेन अधिक पापानि इति अभवत् तर्हि एवं करोतु प्रयोगे धर्मः ज्ञानं यत्किञ्चित् भवतु भवान् प्रयोगं करोति चेदेव अधर्मं प्राप्नोति इति स्वीकुर्मः किम् उदाहरणं पूर्वमपि एतत् अस्माभिः प्रदर्शितं ते सुराः हेलयो हेलय इति कुर्वन्तः परा बभूवुः ते असुराः हे अलयः इति कुर्वन्तः नाम प्रयुञ्जानाः एव परा बभूवुः पराजयं प्राप्तवन्तः प्रयुञ्जानाः इति वेदे अस्ति इत्युक्ते कः अर्थः प्रयोगेण एव पराजयः भवति इति ज्ञायते प्रयोगेणैव अधर्मः भवति ज्ञानेन अधर्मः भवति इति मास्तु प्रयोगेणैव अधर्मः भवति ज्ञानेन अधर्मः भवति इत्यपेक्षया प्रयोगेण अधर्मः इति कथं निश्चेतुं शक्नुमः इति पृष्टे वेदवाक्येन निश्चेतुं शक्नुमः आचारे नियमः आचारे पुनः ऋषिः नियमं वेदयते ऋषिः नाम अत्र वेदवाक्यम् इति अर्थः पूर्वमपि दर्शितं वेदवाक्यस्यापि ऋषिः इति नाम ऋष ज्ञाने इति धातुः अतः ज्ञानम् इत्यस्य वेदवाक्यम् इत्यपि ऋषिः इत्यस्य वेदवाक्यम् इत्यपि आचार्यः ऋषिः इत्यपि अर्थः अस्ति वेदः नियमं प्रकटीकरोति किं ते सुराः हेलयो हेलयः इति कुर्वन्तः परा बभूवुः एवञ्च अत्र भाष्यकारः ज्ञानपक्षस्य निराकरणं करोति ज्ञाने धर्मः इति न प्रयोगेण एव धर्मः इति स्वीक्रियताम् प्रयोगे इत्युक्ते कश्चन अयं साधु शब्दः इति ज्ञात्वा प्रयोगं कुरुते अन्यः अयं साधु शब्दः इति अज्ञात्वा प्रयोगं करोति इत्युक्ते कश्चन चिन्त्यतां देवदत्तः यज्ञदत्तः इति द्वौ देवदत्तः गुरुकुले व्याकरणशास्त्राध्ययनं 7-8 वर्षाणि पठित्वा व्याकरणाध्ययनं कृत्वा साधु शब्दप्रयोगं करोति देवदत्तः यज्ञदत्तः गुरुकुलादिषु न पठितवान् सम्भाषणशिबिरे भागं गृहीत्वा सम्यक् संस्कृत सम्भाषणज्ञानं प्रयोगज्ञानं जानाति सः अधिकं शास्त्रं न पठितवान् देवदत्तः अयं साधु शब्दः अयम् असाधु शब्दः इति ज्ञात्वा प्रकृति प्रत्यय विभाग पूर्वकं सम्यक् ज्ञानं प्राप्य प्रयोगं करोति यज्ञदत्तः तत्सर्वं किमपि न जानाति सः साक्षात् प्रयोगं जानाति अयं साधु शब्दः तावदेव सः जानाति सः प्रयुङ्क्ते इत्युक्ते एकः वैयाकरणः अपरः अवैयाकरणः तत्र उभाभ्याम् अपि जनाभ्यां गौः इति प्रयुज्यते किन्तु वैयाकरणः जानाति गौः इति अयमेव शब्दः व्याकरणशास्त्रेण निष्पन्नः
अन्यः अवैयाकरणः गौः इत्ययं गावी गोणी गोता गोपोतलिका इत्येतत् सदृशः अन्यतमः कश्चन शब्दः। एवञ्च अयं व्याकरणशास्त्रेण निष्पादितः इत्यादिकं किमपि न जानाति। सः साक्षात् शब्दस्वरूपं जानाति, प्रयोगं करोति, तत्र दोषं न करोति, सम्यक् प्रयोगं करोति, तथापि सः साधुशब्दं प्रयुङ्क्ते। तर्हि अग्रिमः वादः, यदि प्रयोगेण पुण्यं भवति तादृशवादम् अङ्गीकुर्मः तर्हि उभयोरपि पुण्यप्राप्त्या साम्यमेव स्यात् खलु इति वदति। अस्तु तर्हि प्रयोगे, अस्तु भवतः कथनानुसारं प्रयोगे धर्मः इति स्वीकुर्मः। प्रयोगे सर्वलोकस्य, पश्यतु, प्रयोगे पुण्यं भवति इति स्वीकुर्मः तर्हि सर्वलोकस्यापि पुण्यं भवति। सर्वः लोकः यदि प्रयोगे धर्मः सर्वो लोकः अभ्युदयेन युज्येत। यदि प्रयोगे धर्मः तर्हि सर्वः लोकः अभ्युदयेन युज्येत। अभ्युदयः नाम पुण्यं। कश्चेदानीं भवतः मत्सरः, यदि सर्वो लोकः अभ्युदयेन युज्येत, भवतः मात्सर्यं। व्याकरणशास्त्रं पठित्वा साधुशब्दप्रयोगं करोति, सोऽपि पुण्यं प्राप्नोति। व्याकरणशास्त्रम् अपठित्वा सम्यक् साधुशब्दप्रयोगं करोति, सः पुण्यं प्राप्नोति। भवतः कष्टं किम्? कस्येदानीं भवतः मत्सरः, अन्यशुभद्वेषः मत्सरः इति शास्त्रे वदति। मात्सर्यं कयोः भवति इत्युक्ते तत्र कथासरित्सागरे वदति, निसर्गसिद्धो नारीणां सपत्नीषु हि मत्सरः। निसर्गसिद्धः सपत्नीषु इत्युक्ते एकस्य जनस्य पत्नी द्वयं, द्वयोः पत्न्योः मध्ये मात्सर्यं भवति। कः श्रेष्ठः, का श्रेष्ठा आवयोः मध्ये इति। तादृशमात्सर्यम् इदानीं भवतः किमर्थं? कस्यापि लोकस्य पुण्यं भवति तर्हि पुण्यं भवतु नाम। वैयाकरणः जानन् साधुशब्दं प्रयुङ्क्ते, अपरः अजानन् साधुशब्दं प्रयुङ्क्ते। तर्हि उभयोः यदि पुण्यं भवति तर्हि भवतु नाम। यदि सर्वो लोकः अभ्युदयेन युज्येत, भवतः मात्सर्यं किम्? न खलु कश्चिन् मत्सरः। प्रयत्न अनर्थक्यं तु भवति। न न न, मम मात्सर्यं किमपि नास्ति। यदि सर्वो लोकः अभ्युदयेन युज्येत, मात्सर्यं न। व्याकरणशास्त्रम् अध्येतव्यम् इति नियमः अस्ति खलु। वैदिकं कर्म अस्ति व्याकरणशास्त्रं। प्रधानं च षट्सु अङ्गेषु व्याकरणम् इति भवता एव आदौ उक्तं। तद् नित्यकर्मवत् करणीयमस्ति। यथा प्रातर्वैदिककर्माणि कुर्वन्ति तद्वत् व्याकरणाध्ययनं प्रतिदिनं कर्तव्यम् इति नियमः अस्ति। सः नियमः व्यर्थः भवति। तर्हि सर्वोऽपि लोकः किं पश्यति इति चेत्, जनाः किं पश्यन्ति? फलमेव पश्यन्ति। वैयाकरणः किं चिन्तयति? बहुश्रमेण व्याकरणम् अधीत्य गौः इत्यादि साधुशब्दान् अहं वदामि, ममापि तावदेव पुण्यं वा? यः अनधीतव्याकरणः तस्यापि पुण्यं भवति इत्युक्ते किमर्थम् अहं व्याकरणम् अधीतवान्? व्याकरणाध्ययनस्य विशेषरूपेण फलं किमपि नास्ति इति तस्य प्रयत्नः अनर्थकः भवेत्। इत्युक्ते अवैयाकरणस्य अपेक्षया विशेषफलं नास्ति इति सः चिन्तयेत्। न खलु मत्सरः, न खलु कश्चिन् मत्सरः। प्रयत्न अनर्थक्यं तु भवति। यदा वयं प्रयत्नं कुर्मः, प्रयत्नस्य किमपि फलं स्यात्। प्रयत्नस्य यदि फलमेव नास्ति, अथवा प्रयत्नस्य विशेषफलं यदि किमपि नास्ति, अथवा अकृतप्रयत्नस्य यत् फलं तदेव फलं कृतप्रयत्नस्यापि इत्युक्ते कोऽपि प्रयत्नं न कुर्यात् इति सः वदति। फलवता च नाम यत्नेन भवितव्यम् इत्यपि दर्शयति। न च प्रयत्नः फलात् व्यतिरेच्यः इति पूर्वपक्षस्य वादः। इत्युक्ते
सर्वोऽपि प्रयत्नः फलेन सहितः स्यात्। लोके कोऽपि प्रयत्नः फलात् न व्यतिरेच्यः इत्युक्ते फलात् न पृथक् करणीयः प्रयत्नः, सर्वस्यापि प्रयत्नस्य फलं स्यात् इति वदति। भाष्ये प्रसंगात् यदि एकः वादः निक्षिप्यते तर्हि तादृशवादे यदि दोषाः भवेयुः तर्हि अस्माभिः किञ्चित् साक्षात् अवगन्तव्यम्। तेषां दोषाणां विषयेपि विचारः तत्र तत्र भवति। तदानीम् अस्माकं चिन्तनधारा एवमेव प्रवर्तते, तदितस्ततः न गच्छेत्। इदानीं का चर्चा प्रचलति इति अस्माभिः सम्यक् स्मरणीयं, जागरूकता अस्माकं स्यात्। इदानीम् अत्र सः किम् उक्तवान्, लोके कोऽपि प्रयत्नः फलात् न व्यतिरेच्यः इत्युक्तवान् किल। लोके कोऽपि प्रयत्नः फलात् न व्यतिरेच्यः वा इति भाष्यकारः पुनः पृच्छति। तद्विषये किं वदति इत्युक्ते सामान्यनीतिविषये भाष्यकारः इदानीं वदति। किमर्थं भवान् एवं वदति? ननु च ये कृतप्रयत्नाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते अत एव साधीयः अभ्युदयेन योक्ष्यन्ते। लोके कोऽपि प्रयत्नः फलरहितः नास्ति वा? पृच्छति। अहं प्रदर्शयामि। बहवः प्रयत्नाः सन्ति, येषां प्रयत्नानां फलमेव न दृश्यते, तथापि वयं प्रयत्नं कुर्वन्तः भवामः। तथापि लोकः यतते एव। यथा उदाहरणं वक्तव्यं चेत् शुनकस्य पुच्छं रुजु कर्तुं प्रयत्नः क्रियमाणः इव केचन जनाः लोकं सम्यक् कर्तुं बहुकालात् प्रयत्नं कुर्वन्तः सन्ति, किन्तु ते स्वयं चिन्तयन्ति अहमेव एतं लोकं सम्यक् कुर्वन् अस्मि इति। यथा ते चिन्तयन्ति तथा एवं भवता क्रियमाणः सर्वः अपि प्रयत्नः सफलः एव इति किमपि नास्ति। भवान् प्रयत्नं कुर्वन् अस्ति, फलमेव कदाचित् न दृश्यते, तथापि लोकः प्रयतते एव। एवञ्च अयं यः न्यायः भवता उक्तः, यत् कं न्यायम् उक्तवान्, फलवता च नाम यत्नेन भवितव्यं, न च प्रयत्नः फलात् व्यतिरेच्यः इति भवान् यं न्यायम् उक्तवान् तत् न शुद्धम्। तं न्यायम् आधारीकृत्य एव तव प्रश्नः प्रयोगे धर्मः अस्ति वा इति। उभयोः समानधर्मः स्यात्। तर्हि कृतप्रयत्नस्य वैयाकरणस्य विशेषफलं न भवेत् इति उक्तवान् किल, तत् नास्ति। फलं नास्ति इति अङ्गीक्रियताम्, प्रयत्नः क्रियताम्, अतः प्रयोगे धर्मः इति अङ्गीक्रियताम् इति। ननु च ये कृतप्रयत्नाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते, अत एव साधीयः अभ्युदयेन योक्ष्यन्ते। इदानीम् एवम् अङ्गीकुर्मः, प्रयोगेण एव धर्मः भवति, परन्तु व्याकरणम् अधीत्य यः वैयाकरणः कृतप्रयत्नः साधुशब्दं प्रयुङ्क्ते तस्य विषये धर्मः किञ्चित् विशेषरूपेण भवति, अथवा तस्य अधिकः धर्मः भवति। यः अकृतप्रयत्नः वैयाकरणः साधुशब्दं प्रयुङ्क्ते तस्य तावत् तदपेक्षया अल्पः धर्मः भवति, सामान्यः धर्मः भवति इति अङ्गीकुर्मः। व्यतिरेकोऽपि वै दृश्यते। ननु च ये कृतप्रयत्नाः वैयाकरणाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते इति कारणात् विशेषरूपेण शब्दान् वदन्ति इति कृत्वा अत एव साधीयः अभ्युदयेन योक्ष्यन्ते, विशेषफलेन तेषां योगः भवति। एवं प्रथमम् उक्तवान् भाष्यकारः। तदनन्तरं भवता एकः न्यायः उक्तः किल, तस्य न्यायस्य निमित्तं वदति व्यतिरेकोऽपि वै लक्ष्यते। एकं व्यतिरेकं दर्शयति, तस्य विशदतया अर्थम् अग्रिमवर्गे पश्यामः। दृश्यन्ते हि कृतप्रयत्नाश्च अप्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः। इदानीं ये कृतप्रयत्नाः सन्ति ते कदाचित् प्रयोगे अप्रवीणाः सन्ति।
ये अकृतप्रयत्नाः सन्ति ते कदाचित् प्रयोगे प्रवीणाः स्युः तत्र फलव्यतिरेकोऽपि स्यात् इति लोके वयं विषयं पश्यामः। किन्तु कमपि प्रयत्नं विना प्रवीणः जातः अकृतप्रयत्नः। अकृतप्रयत्नः प्रवीणः, कृतप्रयत्नः अप्रवीणः इति तत्र तत्र फलव्यतिरेकः अस्ति। कदाचित् फलमेव न भवति। एवञ्च प्रयोगेण एव धर्मः इति द्वितीयपक्षः साधितः। अन्ते भाष्यकारः तस्य सिद्धान्तरूपेण एकं मुद्रावाक्यं वदति। ज्ञाने ज्ञानसहिते धर्मे एव प्रयोगः। इदानीं ज्ञानेन मात्रमपि धर्मः न, प्रयोगेण मात्रमपि धर्मः न, ज्ञानसहित प्रयोगेण एव धर्मः इति उक्त्वा अग्रिमे तस्य उदाहरणमपि भाष्यकारः प्रदर्शयति। तद् वयम् अग्रिमवर्गे पश्यामः। अत्र वयं स्थगयामः। ननु च ये कृतप्रयत्नाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते अत एव साधीयः अभ्युदयेन योक्ष्यन्ते। व्यतिरेकोऽपि वैलक्ष्यते दृश्यन्ते हि कृतप्रयत्नाश्च प्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः तत्र फलव्यतिरेकः अपि अस्ति इति एतावत् अत्र वयं स्थगयामः। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री रामकृष्णार्पणमस्तु। धन्यवादः गुरुवर्य। अद्यतन सारांशः एवं यावत् शक्यते तावत् शुद्धप्रयोगं कर्तुम् अस्माभिः यत्नः करणीयः इति। आम्, तदेव ज्ञानपूर्वके धर्मे एव अभ्युदयः इति तद् वक्ष्यते। अग्रे वयं तद् द्रक्ष्यामः। केवलं ज्ञानेनापि धर्मः नास्ति, केवलं प्रयोगेणापि धर्मः नास्ति। अहं सर्वं जानामि इत्यतः अपि लाभः नास्ति। अहं सर्वं शास्त्रम् अधीतवान्, प्रयोगे अकुशलः अस्ति, अहं सम्यक् प्रयोगं कुर्वन् अस्मि इत्यपि गर्वः मास्तु। भवता किञ्चित् ज्ञातव्यम्। एवं पक्षद्वयमपि महाभाष्यकारः समर्थय बैलेंस करोतु। ज्ञात्वा सम्यक् प्रयोगमपि करोतु। इत्युक्ते ज्ञातव्यमपि ज्ञात्वा प्रयोक्तव्यमपि। या किञ्चित् सूक्ष्मता अस्ति तत्र। अद्भुतम् अद्भुतं, धन्यवादः। श्रीराम जी इतोपि भाषिकाः महोदय, वर्गत्रयम् इतोपि वर्गत्रयम् उत्तमं। तदा पस्मशान्निकं समाप्तं भवति। समाप्यते। आमाम्। ओके, तदेव तद् अनुसृतं वयम् अग्रे चलामः किल। अनन्तरं भवान् उक्तवान् आसीत् किल, एक समासविषये एक वर्गस्य सूत्रसहितम् आरम्भः भवति। तस्य कोऽपि निश्चयः जातः वा? तद् दिनाङ्कनिश्चयः यदा भवति सूचयामि। इतोपि किञ्चित् दिनाङ्कनिश्चयः देव यदा किञ्चित् पूर्वं सूचयति चेत् ये पठन्ति तान् अहं सूचयितुं शक्नोमि। सूत्रं पाठयति किल तद्? आम् आम् आम्। लघुसिद्धान्तकौमुद्याः आधारेण इति चिन्तितवान्। ओ, लघुसिद्धान्त समासपठनम्। आमां, तस्य आधारं कृत्वा कुर्मः। किञ्चित् सरलं भवति। सिद्धान्तकौमुदी चेत् किञ्चिदपि कठिनं भवति। इदानीं प्रयोगार्थं तत् पर्याप्तं भवति वा? रूपाणि प्रक्रियां ज्ञातुं शक्नुमः। इदानीं प्रक्रियाज्ञानार्थम् इदानीं शक्तिम् अनतिक्रम्य यथाशक्ति इति वयं वदामः। तद् केन सूत्रेण भवति, कः समासः तत्र अस्ति इत्यादि विवरणं तदृशं लभ्यते। यद् बहु सम्यक् अस्ति। केचन बहु सम्यक् प्रयोगे विद्यमानाः, किन्तु समासविषये एकमस्ति, सर्वेषां शब्दानां सर्वैः सह समासं कर्तुं न शक्नुमः। पाणिनिः तत्र निर्देशं कृतवान् अस्ति, तेषां शब्दानामेव प्रयोगः इति। अतः वयं तान् शब्दान् तेषां प्रयोगान् ज्ञातुं शक्नुमः। अधिकान् वयं जानीमः, नूतनाः अपि भवन्ति तत्र। केचन अश्रुतपूर्वाः अपि भवन्ति केचन प्रयोगाः, किन्तु तद् अस्माभिः सोढव्यं, तद् अन्यमार्गः नास्ति।
इदानीं तदेव लघुसिद्धान्तकौमुदीम् आधारीकृत्य समासप्रकरणं पठामः चेत् सामान्य भाषाप्रयोगे तत् पर्याप्तं भवति वा? आं निश्चयेन पर्याप्तं भवति। सन्देहः निवारितः भवन्ति कथम् अत्र समासः कथम् आगतः इति सम्यक् समस्या निवारणं भवति। तदेव सम्यक् महोदय। तद् इदानीम् अत्र महाभाष्ये किम् अस्ति, कापि प्रक्रिया न प्रदर्श्यते, केवलं चर्चा एव अस्ति। तत्र तु चर्चा किमपि नास्ति, तद् केवलं प्रक्रिया एव। ओके, सूचयतु भवान् तादृशम् किमस्ति। नमस्ते महोदय, भवान् स्फोटशब्दस्य विषये वदिष्यति इति उक्तं। स्फोटशब्दस्य विषये स्फोटशब्दविषये पुनः एतद् अतिरिच्य एकः अर्धघण्टात्मक एकः वर्गः अस्ति चेत् शक्यते। एतद् वयं कार्यं कुर्मः, यदा समापयामः तदनन्तरम् एकमात्रं वर्गं स्फोटार्थं वयं कुर्मः। धन्यवादः महोदय। धन्यवादाः। धन्यवादः। धन्यवादाः गुरुवर्य। धन्यवादः जी। धन्यवादः गोविंदराज महोदय। धन्यवादः महोदय।